कौसल्या सुप्रजा रामा पूर्वा सन्ध्या प्रवर्तते उत्तिष्ठा नरशार्दूना तव सुप्रभातमरविन्दलोचने भवतु प्रसन्नमुखचन्द्रमण्डले दिदिशङ्करेन्द्र वनिताभिरर्चिते वृषा दयानिधे सप्त ऋषयः समुपास्य सन्ध्यामकाश मनोहराणि आदाय पादयुगमर्चयितुं प्रपन्नाः शेषादृशेखरा विभो तवा सुप्रभातम् तवा सवा त्यात्रै विक्रमादि चरित्रं विबुधास्तुवन्ति भाषापति पठति बासरशुद्धिमारा छेषादिशेखरदिभो तवा सुप्रभातम् ईशात्रफुल्लसरसीरुहनार्य दिव्यदन्धैः शेषादृशेखरा सुप्रभातम् उन्नीयलित्रयुगमुत्तमपञ्जरस्थापात्रावशिष्टकदलीफलपायसानि भुक्त्वा सलिलमतकेलिशुका पठन्ति शेषादृशेखरा विभो तवा सुप्रभातम् मधुरा स्वनया विपञ्च गायत्यनन्तचरितन्तव नारदोटपि भाषा समग्रमसत्कृतचारुरम्यम् शेषाद्रिशेखरविभो तव सुप्रभातम् भृङ्गावळी च मकरन्दरसानुविद्धुङ्कारगीतनिलदैह सहसेवनाया निर्यात्युपान्तसरसि कमलोदरेभ्य शेषात्रीशेखरविभो तव योषागणेन वरदग्निविमध्यमाने

शेषा विभो तव सुप्रभातम् श्रीमन्न वरदाखिल लोक बन्धो श्री श्रीनिवास श्री जगदेक दयिक सिन्धो श्रीदेवता गृह भुजान्तर दिव्यमूर्ते श्रीवे तव सुप्रभातम् श्रीस्वामि पुष्करिणि काप्लव निर्मलाङ्गा श्रेयार्किनोहर विरिञ्चि सनन्दनाद्या द्वारे वसन्ति वरनेत्र हतोत्तमाङ्गा श्रीवेङ्कटाचलपते तव सुप्रभातम् श्रीशेष शैल गरुडाचलवेङ्कटाद्रि नारायणाद्रिवृषवाद्रिवृषाद्रिमुख्या ख्यां त्वदीय वसतेरनि संवदन्ती श्रीवेङ्कटाचलपते तव सुप्रभातं सेवा परा शिव सुरेश कृशानुधर्मा रक्षोऽम्बुनाथ पवमान बद्धाञ्जलि प्रविलसन् निज शीर्षदेशा श्रीवेङ्कटाचलपते तव सुप्रभातं भाटीषु ते विहराज मृगाधिराजा स्वाधिकारीवेङ्कटाचलपते सूर्येन्दु भौम बुधवाग्पति काव्यशौरी दिविशत् दिविषत्परिषत् प्रधानः त्वस चरमावधि दास दासा फुरितोत्तवाङ्गा स्वर्गापवर्ग निरपेक्ष निजान्तरङ्गः कल्पागमा कलनयाङ्ग्लपुलतां लभन्ते श्रीवेङ्कटाचलपते तव सुप्रभातम् त्वद्गोपुरा द्रशिखराणि निरीक्षमाणा स्वर्गापवर्ग पदवीन् परमाश्रयन्तः मर्त्या मतिमाश्रयन्ते श्रीवेङ्कटा तव सुप्रभातम् तव सुप्रभातम् भूमिनायक दयादि गुणामृताब् देवादिदेवा जगदेका शरण्यमूर्ते मूर्ते श्रीवन्दनन्ता गरुडादिभिः रर्चिताङ्ग्रे श्रीवेङ्कटाचलपते तव सुप्रभातम् श्रीपद्मनाभ पुरुषोत्तमा वासुदेवा वैपुङ्ख माघव घना चक्रपाणे श्रीभक्त चिह्न शरणादता परिजाता श्रीवेङ्कटाचलपदे तव सुप्रभातम् कन्दर्प दर्पहर सुन्दरा दिव्यमूर्ते शान्तापु चाम्बुरुः कुट्मला लोल कल्याण निर्मल गुणाकरातिष्ठे श्रीवेङ्कटाचलपदे तव सुप्रभातम् मीना कृते कमठ गोलसिंहवर्निन् स्वामिन् परश्व कपोधना रामचन्द्र श्री वेङ्कटाचलपते तव सुप्रभातम् एलालवङ्गघनसार सुगन्वितीर्थम् दिव्यं वियत्सरिति हेमघटेषु पूर्णम् भूत्वाद्य वैदि काशि कामणयः प्रहृष्टा तिष्ठन्ति वेङ्कटपते तव सुप्रभातम् अस्वानुदेति विकचानि सरोरुहाणि सम्पूरयन्ति निनदैह कुभो विहङ्गा श्रीवैष्णवा सततमर्थिता मङ्गलास्ते धामाश्रयन्ति तव वेङ्कट सुप्रभातम् संवादय सुरवरा समहर्षयस्ते सन्तस्तनन्दना मुखास्वखा योगिवर्या धामान्तिके तवा हि मङ्गला वस्तु सस्ता श्रीवेङ्कटाचलपते तव सुप्रभातम्